नमस्सर्वेभ्यः अस्माकं समासवर्गे भवतां सर्वेषां स्वागतं। गतवर्गे अस्माभिः दृष्टं यत् त्रयाणां संज्ञानां सहवासः भवति, उपसर्गसंज्ञा, गतिसंज्ञा, निपातसंज्ञा इति। तर्हि इदानीं प्रादिः ये प्रादयः सन्ति तेषां पदसंज्ञा अस्ति, सुप्रत्ययस्य विधानानन्तरं तेषां पदसंज्ञा अस्ति, परन्तु तत्र सुप्रत्ययः न दृश्यते। तेभ्यः सुप्रत्ययः न दृश्यते इत्युक्ते सुप्रत्ययस्य लोपः जातः। केन सूत्रेण लोपः जातः इति चेत् अव्ययात् आप्सुपः इत्यनेन लोपः जातः। अतः एव अत्र एतेषाम् अव्ययम् इति वयं वदामः खलु, प्र इति अव्ययम् इति वदामः। तर्हि तत्र अव्ययसंज्ञा जाता। अव्ययसंज्ञा कथं जाता इति चेत् स्वरादिनिपातम् अव्ययम् इत्यनेन अव्ययसंज्ञा जाता। तर्हि निपातसंज्ञा भवेत् तदानीमेव अव्ययसंज्ञा भवति। अव्ययसंज्ञा अस्ति इति कृत्वा अव्ययात् आप्सुपः इत्यनेन सुप्रत्ययस्य लोपः भवति। अतः अत्र आहत्य निपातसंज्ञा अपि अस्ति, अव्ययसंज्ञा अपि अस्ति। अत्र स्वरादिनिपातम् अव्ययम् इति सूत्रं इति क्षणम् एकक्षणं क्षम्यताम्। स्वरादिनिपातम् अव्ययम् इति सूत्रं। तर्हि तत्र स्वरादिनिपातम् अव्ययं, स्वरादिनिपातम् अव्ययम् इति 1137 अस्ति। अपि च तत्र प्रागीश्वरानिपाताः इति 1456 अस्ति। तर्हि स्वरादिनिपातम् अव्ययम् इत्यनेन तत्र अव्ययसंज्ञा तु अत्र आकडारात् एका संज्ञा इति अधिकारे नास्ति अव्ययसंज्ञा। अतः अव्ययसंज्ञा स्वतन्त्रतया स्थातुं शक्नोति, क्लेशः नास्ति। निपातसंज्ञा तु प्रागीश्वरनिपाताः इति अधिकारे एव प्रादयः इति सूत्रमस्ति। प्रादयः इति सूत्रेण एव निपातसंज्ञा भवति। अद्रव्यवाचिषु अर्थेषु प्रादीनां निपातसंज्ञा भवति। निपातसंज्ञा तु आकडारात् एका संज्ञा इति अधिकारे वर्तते। तदनन्तरं क्रियायोगे गतिसंज्ञा अपि भवति, उपसर्गसंज्ञा अपि भवति। इदानीम् अव्ययसंज्ञा अस्ति चेत् क्लेशः नास्ति। अव्ययसंज्ञा तु आकडारात् एका संज्ञा इति अधिकारे नास्ति। तर्हि इदानीम् अत्र तिस्रः संज्ञाः सन्ति: निपातसंज्ञा, गतिसंज्ञा, उपसर्गसंज्ञा। इदानीम् एतेषां त्रयाणां सहवासः एतासां त्रयाणां सहवासः, संज्ञानां सहवासः भवति वा इति प्रश्ने सति तत्र गतिश्च इति सूत्रमस्ति खलु, गतिश्च इति सूत्रं। तर्हि तत्र चकारग्रहणेन पूर्वं याः संज्ञाः उक्ताः तासां निष्कासः न भवति, ताः संज्ञाः अपि तिष्ठन्ति। अतः अत्र निपातसंज्ञा, गतिसंज्ञा, उपसर्गसंज्ञा इति तिस्रः अपि संज्ञाः भवन्ति। अनन्तरम् अव्ययसंज्ञा अपि भवति। अव्ययसंज्ञा तु अस्मिन् अधिकारे एव नास्ति, अतः अव्ययसंज्ञा अपि भवति इति कृत्वा तत्र चतस्रः संज्ञाः भवन्ति। चतस्रः संज्ञाः तत्र भवन्ति, न कोऽपि क्लेशः। तर्हि इदानीं किं विजयलक्ष्मी भगिनी अवगतं वा? श्रूयते वा? सम्यक् श्रूयते न, अहं न जानामि भगिनि, भवत्याः लैन् मध्ये क्लेशः अस्ति। अन्ये श्रोतुं शक्नुवन्ति खलु? आम् आम् भगिनी, एकवारं चतस्रः संज्ञाः नामानि वदति वा? एकं तु अव्ययसंज्ञा, निपातसंज्ञा, तस्मात् उपसर्गसंज्ञा इति चतस्रः संज्ञाः सन्ति। अतः तत्र क्लेशः नास्ति। ओके, तर्हि इदानीं तत्र गतिसंज्ञां कर्तुं तु एकं सूत्रमस्ति, गतिश्च इति सूत्रं। तर्हि गतिश्च इति सूत्रेण प्रादीनां क्रियायोगे गतिसंज्ञा भवति। यत्र केवलं प्रादीनाम् उल्लेखः अस्ति। प्रादीनां प्रपराप इति 22 प्रादयः ये सन्ति तेषां क्रियायोगे गतिसंज्ञा भवति। तादृशगतिसंज्ञकस्य प्रादेः कृदन्तेन प्रातिपदिकेन यः समासः भवति सः समासः गतिसमासः।
इदानीं तत्र गतिसमासं कर्तुम् एकमेव सूत्रमस्ति कु गतिप्रादयः इति सूत्रं। तर्हि यस्य कस्यापि गतिसंज्ञा वर्तते तस्य कृदन्तेन सह समासः गतिसमासः कृदन्तप्रातिपदिकेन। तर्हि इदानीं गतिसंज्ञा अन्यैः सूत्रैः अपि गतिसंज्ञा जायते। तादृशसूत्राणि कानि इति इदानीं चिन्तनम् आरब्धमासीत्। गतवर्गे अस्माभिः दृष्टम् ऊर्यादि च्वीडाचश्च इति प्रथमं सूत्रम्। अनेन केवलं गतिसंज्ञा एव क्रियते। कस्य क्रियते गतिसंज्ञा इति चेत् ऊर्यादिगणे ये शब्दाः सन्ति स्विप् प्रत्ययान्तशब्दः डाच् प्रत्ययान्तशब्दः इति एतेषां शब्दानां क्रियायोगे इत्युक्ते कृ अस् त्रयः धातवः एतैः योगे गतिसंज्ञा भवति। अपि च तादृशधातुभ्यः यदा कृत् प्रत्ययः विधीयते तदानीं गतिसमासः जायते। इत्युक्ते प्रथमतया ऊर्यादिगणे कश्चन शब्दः भवेत् अथवा च्वी प्रत्ययान्तशब्दः यस्मात् च्वी प्रत्ययस्य विधानं जातं तादृशशब्दः च्वी प्रत्ययान्तशब्दः अथवा यस्मात् शब्दात् डाच् प्रत्ययस्य विधानं जातं तादृशशब्दः डाच् प्रत्ययान्तशब्दः। तर्हि तत्र डाच् प्रत्ययान्त शब्दः च्वी प्रत्ययान्तशब्दः ऊर्यादिगणस्य शब्दः तादृशशब्दात् कृ धातुः भू धातुः अस् धातुः भवेत्। अनन्तरं तस्मात् तत्र कश्चन कृत् प्रत्ययः भवेत्। तदानीं तत्र गतिसमासः जायते कुगतिप्रादयः इत्यनेन। यदा केवलम् ऊर्यादिगणस्य शब्दः यः शब्दः च्वी प्रत्ययान्तशब्दः डाच् प्रत्ययान्तशब्दः तेभ्यः कृ भू अस् इति धातोः विधानं भवति तदानीं केवलं गतिसंज्ञा जायते। तादृशगतिसंज्ञकस्य गतिसंज्ञकात् शब्दात् तत्र कश्चन कृत् प्रत्ययः विहितः भवति चेत् तदानीं गतिसमासः जायते। तर्हि इदानीम् अत्र क्रमेण तत्र ऊर्यादिगणे के शब्दाः इति तत्र ऊर्यादिगणे बहवः शब्दाः सन्ति। तत्र सामान्यतया किं वयं पश्यामः इति चेत् ऊरीकृत्य उररीकृत्य इति सामान्यतया वयं पश्यामः। अन्ये समासाः अपि सन्ति। तद् प्रायः साहित्येषु वयं द्रष्टुं शक्नुमः। तर्हि इदानीम् ऊर्यादिगणे एते शब्दाः सन्ति। ततः आरभ्य एकवारं वयं पठामः। तर्हि किं शोभा भगिनी पठति वा? आं भगिनि। ऊर्यादिगणे एते शब्दाः सन्ति ऊरी उररी पापी ताली अताली वेताली धूसी इति। These are expressive words often used in dramatic or ritual contexts to convey intense emotion, violence or exclamation. Shakala, samshakala, dhvamshakala, क्षम्यतां, dhvamshakala एते शकलादि शब्दाः हिंसार्थकाः सन्ति. Words denoting violence or breaking apart. Gulagudha, I am peedarthakah. This word implies pain or torment. Sajuhu, I am saharthakah, denotes association or togetherness. Phalu, phali, vikali, akli, vikli, astu. Vikli, akli, iti, vikare. These indicate transformation or change. Aloshti, karali, kevali, shevali, varshali, masmasa, masamasa एते हिंसार्थकाः denote violence, terror or fierce qualities. श्रौषट, वौषट, वषट, स्वाहा, स्वधा, बंधा, pradus, shrat, avis. These are Vedic exclamations or ritual utterances used in sacrificial contexts. They denote ritual sounds or sacrificial invocations. एतेषां शब्दानां कृ भू अस् इत्येतैः धातुभिः योगे एव यदा गतिसंज्ञा जायते तदा गतिसमासः अपि जायते कुगतिप्रादयः इति सूत्रेण। अयं समासः नित्यः भवति किन्तु समासः केवलं धातुभिः सह न भवितुमर्हति। अतः
समासं कर्तुं धातुतः कृत् प्रत्ययस्य विधानं भवति तदा कृदन्तप्रातिपदिकं लभ्यते सुप्रत्ययस्य विधानात् प्रागेव असुबन्तस्य कृदन्तस्य ऊर्यादिगणे पठितैः गतिसंज्ञकैः सह गतिसमासः भवति। तत्र ऊर्यादिगणे एते शब्दाः सन्ति ऊरि उररि पापि ताली अताली वेताली धूसी इति। अत्र पदानि भिन्नानि पदानि दत्तानि सन्ति तेषाम् अर्थाः के इति। तर्हि एते तु तत्र वयलेन्स् अपि च रिचुवल् काण्टेक्ट्स् एक्स्प्रेसिव् वर्ड्स् तत्र भवन्ति। तद् अपि च शकला संशकला वदनीयं वा पुनः भगिनी यत् पठितं तत्र केवलं पुनः वक्तव्यम् इति नास्ति अत्र पुनः वक्तव्यम् इति नास्ति। शब्दाः तु वयम् एते शब्दाः सन्ति इति जानीमः। तर्हि कदा एतेषां शब्दानां कदा गतिसंज्ञा भवति? तत्र केवलं कृ भू अस् इत्येतैः धातुभिः एव योगे गतिसंज्ञा भवति। अपि च तत्र कुगति प्रादयः इत्यनेन गतिसमासः भवति। वयं दृष्टवन्तः अनेकानि सूत्राणि सन्ति यैः गतिसंज्ञा तु भवति किन्तु गतिसमासः तु केवलं कुगतिप्रादयः इत्यनेन एव भवति इति। अपि च अयं समासः नित्यसमासः किन्तु साक्षात् धातुतः समासः न भवति। तत्र धातुः तदनन्तरं कृत् प्रत्ययः अपि कृदन्तप्रत्ययः अपि आगच्छेत् प्रक्रियायां तदा एव समासः भवति। अपि च ऊर्यादिगणे पाठितैः समास गतिसंज्ञकैः तत्र पूर्वमेव गतिसंज्ञा अस्ति तेषां भवत्या उक्तम् आरम्भे तदा गतिसमासः भवति इति विषयः अस्ति तत्र। इत्युक्ते आम् समीचीनं भगिनि सम्यक् अस्ति। तर्हि अत्र अनेन ऊर्यादिगणे ये शब्दाः सन्ति तेषां गतिसंज्ञा भवति कृ भु अस् इत्येतैः योगे। तत्र तावदेव अस्ति चेत् समासः न भवति परन्तु कृ भु अस् इति ये धातवः सन्ति तेभ्यः कृत् प्रत्ययस्य विधानमपि भवेत् तदानीमेव समासः भवति गतिसमासः भवति। अत्र मसमस इति शब्दः प्रादेशिकभाषासु अस्ति खलु? कोऽपि जानाति वा? मसमस मसमस न श्रुतं भगिनि। न श्रुतं वा? आं भगिनि श्रुतं खलु? इति खलु मसमस नाम तत्र लेज़ि इति खलु? आं भगिनि। अहं चिन्तयामि संस्कृतभाषात् एव संस्कृतभाषातः एव आगतः शब्दः परन्तु अत्र हिंसार्थकः इति उक्तं तत्र प्रादेशिकभाषासु हिंसार्थकः नास्ति। अस्तु यत्किमपि भवतु। तर्हि इदानीम् अग्रे वाक्यद्वयम् अस्ति तत् पठित्वा अग्रे पठनीयं। तत्र उषा भगिनी पठतु। न्यासकारः वदति यत् स्रौषडादीनां स्वधापर्यन्तानां चातिषु पाठात् अक्रियायोगे अपि निपातसंज्ञा भवति। ओके स्रौषट् वौषट् स्वाहा इत्येतेषां पाठः अत्र अपि क्रियते तथा छादिगणे अपि कृतः वर्तते यतोहि तेषां क्रियायोगस्य अभावे अपि निपातसंज्ञा जायते। ओके न्यासकारः वदति श्रौषड् आदीनां स्वधापर्यन्तानां शब्दानां छादिषु छादयो सत्वे छादिषु पाठात् अक्रियायोगे अपि निपातसंज्ञा भवति। वयं जानीमः छादयो सत्वे इत्यनेन च आदिगणशब्दाः कृते असत्वे अर्थे निपातसंज्ञा अस्ति इति। सो पाठात् अक्रियायोगे निपातसंज्ञा भवति श्रौषडादीनामपि। श्रौषट् वौषट् स्वाहा इत्येतेषां पाठः अत्र अपि क्रियते
तथा चादिगणे अपि कृतः वर्तते यतोहि तेषां क्रियायोगस्य अभावे अपि निपातसंज्ञा जायते। चादयो सत्त्वे इत्यनेन क्रियायोगस्य अभावः अस्ति तथापि निपातसंज्ञा जायते। निपातसंज्ञा अस्ति चेत् अत्र गतिसंज्ञा अपि गतिसंज्ञा अपि अस्ति इति वयं जानीमः। बहवः शब्दाः सन्ति। न निपातसंज्ञा अस्ति चेत् गतिसंज्ञा अपि भवति इति न। गतिसंज्ञा क्रियायोगः अस्ति चेदेव भवति, अक्रियायोगे अक्रियायोगे गतिसंज्ञा नास्ति। उपसर्गः क्रियायोगे तदानीमेव गतिसंज्ञा अस्ति। अस्तु अस्तु, आं भगिनि। बट् निपातसंज्ञा चादयो सत्त्वे इत्यनेन असत्त्वे अस्ति चेत् चादिशब्दाः निपातसंज्ञा भवति। अत्र यत् दत्तं चादिगणे अपि कृतः वर्तते खलु। आम्, शौषटि चादिगणे ये शब्दाः, एते शब्दाः सन्ति तेषां केवलं निपातसंज्ञा भवति, परन्तु क्रियायोगं विना। ओ अस्तु अस्तु, क्रियायोगं विना असत्त्वे अर्थे निपातसंज्ञा भवति। इत्युक्ते अत्र एते शब्दाः खलु, तत्र किमस्ति, श्रौषट् वौषट् वषट् स्वाहा स्वदा इति एतेषां शब्दानां क्रियायोगे अपि गतिसंज्ञा भवति, अक्रियायोगे अपि गतिसंज्ञा भवति, अद्रव्यवाचिषु अर्थे असत्त्वे। ओके, तत् केवलं प्रासङ्गिकम् इति कृत्वा उक्तं, तत्र एतेषां प्रयोगः केवलं वेदे एव भवति। आं भगिनि, ऐ हेव् हर्ड् दोस् श्रौषट् वौषट्, दे डू द अराउण्ड् द हेड् एण्ड् I say that in the Rudram and all that. या अत्र किमर्थं सर्वेषां क्लेशः अस्ति श्रवणार्थं? तत्र अत्र केवलं भारतदेशे क्लेशः वा? अनिमा भगिनी श्रोतुं शक्नोति वा? आम्, अत्र कोऽपि प्रश्नः नास्ति। ओके, सरला भगिनी श्रोतुं शक्नोति वा? आं भगिनि, सम्यक् श्रोतुं शक्नोमि। ओके, तर्हि अमेरिकादेशे ये सन्ति ते श्रोतुं शक्नुवन्ति। वंशी भगिनी श्रोतुं शक्नोति वा? आम्, अधुना तु सम्यक् अस्ति भगिनि, अधुना तु पूर्वं क्लेशः आसीत्, अधुना तु सम्यक् अस्ति। पूर्वं लागिन् कृतवती, पुनः लागिन् कृतवती। तर्हि श्रीराममहोदय, भवान् अपि बहिः गत्वा पुनः आगच्छतु, अत्र प्रायः भवतां कनेक्षन् मध्ये क्लेशः अस्ति। भगिनि, अक्रियायोगे इत्युक्ते सुबन्तं पदं भवेत्? अक्रियायोगे अपि इत्युक्ते सुबन्तं पदम् अस्ति वा नास्ति वा? अस्ति वा नास्ति वा? केवलं चादिषु अर्थेषु श्रौषट् इति पदस्य किं निपातसंज्ञा सुबन्तं भवेत् इति अत्र नोक्तम्। अस्तु अस्तु, इदानीं साक्षात् उदाहरणं, प्रथमम् उदाहरणं पठतु उषा भगिनी। ऊर्यादिगणे पठितानां शब्दानां गतिसमासस्य विवरणं दीयते। ऊरि उररि अङ्गीकरणम् अथवा विस्तारकरणम् इत्यर्थः। अस्तु, अङ्गीकारं कृत्वा इति ऊरी कृत्वा इति ऊरीकृत्य, शान्तिम् ऊरीकृत्य सर्वे जनाः सहवासं कुर्वन्तु। ओके, शान्तिम् ऊरीकृत्य अङ्गीकृत्य, शान्तिम् अङ्गीकृत्य सर्वे जनाः सहवासं कुर्वन्तु इति अत्र उदाहरणं दत्तं। त्वा अग्रे पठामि भगिनि। त्वा तोसून् कसुनः इति सूत्रेण त्वा, तस्मात् पूर्वम् अत्र विग्रहवाक्यम्, अत्र तत्र पदानि कानि, तत्र कैः सह समासः जायते? ऊरी कृत्वा इति इत्यस्य कृते ऊरी इति शब्दः वयं दृष्टवन्तः। गति शब्दाः, what do we call that, निपातसंज्ञा खलु। पूर्वं यत् वयं दृष्टवन्तः, भवती भगिनी पठितवती, ऊरि उररि ऊर्यादिच्वीडाचश्च ऊर्यादिगणे ये शब्दाः सन्ति इति वयं दृष्टवन्तः। ऊरी इति शब्दः, ऊरी शब्द ऊरी कृत्वा इति ऊरी कृत्वा त्वाप्रत्ययेन अत्र कृदन्तशब्दः
ऊरीकृत्य इति अस्ति ऊरीकृत्य इत्यपि कृदन्तशब्दमेव ऊरीकृत्य अङ्गीकारं कृत्वा इति अङ्गीकारं कृत्वा ऊरी इत्यस्य अर्थः अङ्गीकारं कृत्वा इत्येव ऊरीकृत्वा इति ऊरीकृत्वा इत्येव ऊरीकृत्य इति गतिसमासः भवति अत्र एकक्षणं भगिनि एकक्षणं सम्यक्तया उक्तवती परन्तु इतोपि किञ्चित् विवरणं दातव्यं तर्हि ऊरी इति शब्दः ऊर्यादिगणे अस्ति इति कृत्वा गतिसंज्ञकः इति न ऊरी इति शब्दस्य योगः कृ धातुना सह अस्ति ऊरियोगः कृ इति धातुना सह योगः अस्ति इति कृत्वा ऊर्यादिगणे कश्चन शब्दः ऊरी इति शब्दः पठितः तस्य कृ धातोः योगः अपि वर्तते इति कृत्वा ऊरियोगः कृ इत्यस्य गतिसंज्ञा भवति इदानीं तर्हि इदानीं तादृशगतिसंज्ञकस्य कृदन्तेन सह समासः तर्हि इदानीम् ऊरियोगः कृ इत्यस्य गतिसंज्ञा तर्हि कृ धातुतः यदा त्वाप्रत्ययः अथवा ल्यप् प्रत्ययः त्वाप्रत्ययस्य स्थाने ल्यबादेशः त्वाप्रत्ययः यदा विहितः भवति तदानीं कृत्वा इति प्रातिपदिकमस्ति ऊरी इति पदमस्ति तर्हि ऊरी इति पदस्य ऊर्यादिगणे पठितस्य शब्दस्य गतिसंज्ञकस्य कृत्वा इति पदेन सह समासः जायते तर्हि कृत्वा इत्यत्र कृदन्तप्रातिपदिकमस्ति तत्र ऊरी इति शब्दः अस्ति चेदपि तत्र ल्यबादेशः भवति ल्यबादेशस्य सूत्रम् अग्रे वयं पश्यामः समासे अनै पूर्वेत्यो ल्यप् इति सूत्रेण तत्र त्वाप्रत्ययस्य स्थाने ल्यबादेशः भवति तर्हि ऊरीकृत्य इति प्रातिपदिकं लभ्यते तर्हि कयोः समासः इति प्रश्ने सति ऊरी इति शब्दस्य कृत्य इति कृदन्तप्रातिपदिकेन सह समासः गतिसमासः कथं भवति इति चेत् ऊरीकृ इत्यस्य गतिसंज्ञा तर्हि ऊरी कृयोगः ल्यप् इति प्रसङ्गे तदानीम् ऊरी इत्यस्य कृत्य इति कृदन्तप्रातिपदिकेन समासः गतिसमासः इति वक्तुं शक्यते अस्तु भगिनि इदानीं निपातसंज्ञा अस्ति इति उक्तवती खलु तर्हि इदानीं तत्र तस्मिन् विषये चिन्तनं करोतु निपातसंज्ञा ऊरी इति शब्दस्य ऊरी इति ऊर्यादि च्वित् दाचश्च इति सूत्रं निपातसंज्ञा अधिकारे वर्तते अतः ऊरी इति शब्दस्य निपातसंज्ञा अपि अस्ति निपातसंज्ञा अस्ति चेत् स्वरादिनिपातम् अव्ययम् इत्यनेन अव्ययसंज्ञा अपि अस्ति ऊरी इत्यस्य अव्ययसंज्ञा अपि अस्ति कृत्य इत्यस्य अपि अव्ययसंज्ञा अस्ति कृत्य इति तु त्वातोऽस्मिन् कसुनः इत्यनेन कृत्य इत्यस्य अव्ययसंज्ञा तर्हि इदानीम् ऊरी इत्यस्य अव्ययसंज्ञा कृत्य इत्यस्य अव्ययसंज्ञा इति कृत्वा समग्रस्य अपि अव्ययसंज्ञा भवति तर्हि ऊरीकृत्य इति अव्ययमस्ति तर्हि तादृश अव्ययात् सुप् उत्पत्तिः भवति चेत् सुप्रत्ययस्य लोपः भवति अतः ऊरीकृत्य इति इदानीं पदमपि अस्ति प्रातिपदिकमपि ऊरीकृत्य पदमपि ऊरीकृत्य ओके अस्तु भगिनि धन्यवादः इदानीं किञ्चित् ततः अग्रे त्वातोऽस्मिन् कसुनः इति सूत्रं वयं पठामः किम् उमा भगिनी पठितुम् इच्छति वा प्राप्तं वा कुत्र अस्ति इति सिद्धा अस्ति वा भवती उमा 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 भगिनी अन्म्यूट् करोतु भगिनि पठतु स्वातोऽस्मिन् कसुनः स्वातोऽस्मिन् कसुनः इति सूत्रेण कृत्वा इति तान्तस्य अव्ययसंज्ञा जायते तान्तस्य न त्वान्तस्य इति वक्तव्यं त्वान्तस्य तान्तस्य न त्वान्तस्य अव्ययसंज्ञा जायते क्री इति धातोः योगे पूर्यादिक्षुदाश्च इति सूत्रेण पूरि इत्यस्य गतिसंज्ञा भवति प्राग्रीश्वरा निपाताः इत्यस्मिन् अधिकारे ऊर्यादिक्षु
ऊर्यादिक्रीडाश्च इति सूत्रं वर्तते अतः निपातसंज्ञा च भवति स्वरादिनिपातमव्ययम् इत्यनेन सूत्रेण निपातानाम् अव्ययसंज्ञा भवति ऊरि इति शब्दः अपि अव्ययम् कृत्वा इति शब्दः अपि अव्ययम् अतः अनयोः परः यदा सुबुत्पत्तिः भवति तदा सुपः लुक् भवति अव्ययादात् सुपः इत्यनेन सूत्रेण अव्ययादाप्सुपः इत्यनेन सूत्रेण अव्ययात् परस्य प्रत्ययानां सुप् प्रत्ययानां च लुक् भवति द्वयोः पदयोः सुपः लुक् भवति इति कारणेन अलौकिकविग्रहः न भवति स्वान्तो सुन् कसिनः इति सूत्रम् 1140 क्री धातोः योगे ऊर्यादि ऊरि इत्यस्य गतिसंज्ञा भवति ऊर्यादि निपात संज्ञा ओके ऊर्यादिष्टाश्च इति सूत्रेण निपातसंज्ञा भवति न न न न ऊर्यादिच्छ्वीदाचश्च इति सूत्रेण ऊरि इति शब्दस्य कृ धातोः योगः यदा भवति तदानीं गतिसंज्ञा जायते न तु निपातसंज्ञा अत्र थर्ड् लैन् इत्यस्मिन् अधिकारे ऊर्यादिच्छ्वदाश्च इति सूत्रं वर्तते अतः निपातसंज्ञा च भवति आम् इत्युक्ते प्रागेश्वरान् निपातः इति अधिकारः वर्तते तस्य अधिकारस्य परिधौ एव ऊर्यादिच्छ्वीदाचश्च इति सूत्रमपि वर्तते इति कृत्वा ऊर्यादिगणे ये शब्दाः सन्ति ते सर्वे अपि निपाताः ओके ओके निपाताः भवति भगिनी अत्र ऊर्यादि च्विद् आच् अश्च सम्यक् वा ऊर्यादि च्वी डाचश्च ऊर्यादि च्विड् न च्वी डाचश्च ओ च्वी डाचश्च अत्र कथं स्प्लिट् करोति च्वी इति च्वी प्रत्ययान्तशब्दः डाच् प्रत्ययान्तशब्दः ओ डाच् अस्तु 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 भगिनि ऊरि शब्दः अव्ययं कृत्वा अपि अव्ययं परस्पर निपातसंज्ञा भवति इति कृत्वा स्वरादिनिपातम् अव्ययम् इत्यनेन निपातसंज्ञकानाम् अव्ययसंज्ञा अपि भवति अतः ऊरि शब्दस्य अव्ययसंज्ञा अपि अस्ति ओके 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 अवगतं सो ऊरि इति शब्दः निपातसंज्ञा भवति तस्मात् अव्ययमपि भवति अव्यय ऊरि शब्दः कृत्वा अपि अव्ययम् अत्र अनयोः परः सुबुत्पत्तिः भवति तदा सुपः लुक् भवति अव्ययात् आप्सुतः अव्ययात् आप्सुतः इति सूत्रेण सुबुत्पत्तिः भवति इत्यनेन सूत्रेण अव्ययात् आप्सुतः इत्यनेन सूत्रेण अव्ययात् परस्य न अवगतम् अत्र न इदानीं पश्यतु ऊरि शब्दस्य निपातसंज्ञा अस्ति इति कृत्वा अव्ययसंज्ञा अपि अस्ति तर्हि ऊरि इति अव्ययं कृत्वा इति शब्दस्य अव्ययसंज्ञा अस्ति त्वातोसुन् कसुनः इत्यनेन त्वाप्रत्ययान्तस्य अव्ययसंज्ञा भवति ओके तर्हि इदानीम् ऊरि इत्यस्य अपि अव्ययसंज्ञा कृत्वा इत्यस्य कृत्य इत्यस्य अपि अव्ययसंज्ञा तर्हि द्वयोः अव्ययसंज्ञा अस्ति इति कृत्वा समग्रस्य तत्र ऊरीकृत्य इति समग्रस्य अपि अव्ययसंज्ञा अस्ति अव्ययसंज्ञा अस्ति इदानीं तस्मात् यदा सुप्रत्ययस्य विधानं भवति इदानीम् ऊरीकृत्य इति प्रातिपदिकं तादृशप्रातिपदिकात् सुप्रत्ययस्य विधानं यदा भवति तदानीं सुप्रत्ययस्य लोपः भवति अव्ययसंज्ञकात्
सुप्रत्ययः विद्यते चेत् तस्य लोपः भवति अव्ययात् आप्सुपः इत्यनेन। अस्य सूत्रस्य विवरणम् अत्र अव्ययीभावसमासप्रकरणे अस्माभिः दृष्टं। यत्र अव्ययीभावसमासः भवति तस्मात् सुबुत्पत्तिः भवति, तत्र सुप्रत्ययस्य लोपः भवति खलु। उपवनस्य समीपम् उपवनम् इत्यत्र उपवनं योगः सुप् सुप् इत्यस्य लोपः। ओके, तर्हि इदानीम् एतावता ऊरी कृत्वा इति प्राप्तं। तत्र कृत्वा त्वा प्रत्ययस्य स्थाने यवादेशः कथं भवति इति ज्ञातव्यं, तद् अग्रे पश्यामः। तर्हि अरुणा भगिनी अग्रे पठतु। भगिनी तत्र तान्तस्य इति लिखितं न त्वान्तस्य। मया उक्तं खलु तत्र मुद्रणदोषः अस्ति, परिष्करोमि इति। ओ एवं वा, अस्तु क्षम्यतां, मया यद्यपि नित्यसमासः इति कारणेन अलौकिकविग्रहः न भवितुम् अर्हति, तथापि ऊरी कृत्वा इति अर्थप्रदर्शनात्मात्रम् अस्ति। ऊरी कृत्वा इति दशायां गतित्वात् कुगतिप्रादेयः इति सूत्रेण समासः जायते। समासत्वात् प्रातिपदिकसंज्ञा भवति। प्रथमानिर्दिष्टम् उपसर्जनं प्रथमानिर्दिष्टत्वात् गतसंज्ञकस्य ऊरी इति पदस्य पूर्वनिपातः भवति। ऊरी इव कृ इव कृत्वा इति भवति। अधुना समासे अनङ् पूर्वे त्वा यप् इति सूत्रेण अनङ् पूर्वके समासे त्वा प्रत्ययस्थाने ल्यप् आदेशः भवति। ऊरी कृ ल्यप्। अधुना ह्रस्वस्य पिति कृति तुक् इति सूत्रेण इत्यनेन ह्रस्ववर्णस्य तुक् आगमः भवति कृत्संज्ञके पित् प्रत्यये परि। ऊरी कृ इव तुक् योग य ऊरीकृत्य भवति। एवमेव ऊरीकृतम् इति पदमपि भवति। प्रथमं निपातसंज्ञा अस्ति ऊरी शब्द विषये केन सूत्रेण निपातसंज्ञा भवति? ऊरी च्वी डाच् इति सूत्रेण निपातसंज्ञा भवति ऊरी शब्दः। तेन सूत्रेण निपातसंज्ञा न भवति, तेन सूत्रेण गतिसंज्ञा एव भवति। परन्तु तादृशसूत्रं प्रागेश्वरान् निपाताः इति अधिकारे वर्तते। अतः प्रागेश्वरान् निपाताः इत्यस्मात् निपाताः इत्यस्य अधिकारः ऊर्यादि च्वीदाचश्च इत्यस्मिन् सूत्रे अपि वर्तते इति कृत्वा अत्र ऊर्यादि च्वीदाचश्च इत्यत्र ये ये शब्दाः उक्ताः तेषां सर्वेषाम् अपि निपातसंज्ञा भवति। ओके ओके, धन्यवादः। तदनन्तरं लौकिकविग्रहः न भवति। अत्र ऊरी कृत्वा इति दशायां गतित्वात् कुगतिप्रादेयः इति सूत्रेण समासः जायते। एकनिमिषः, ह्रस्वस्य पिति कृति न एकक्षणं भगिनी समापयति, तदनन्तरं पृच्छतु। समापयतु भगिनी। समासत्वात् प्रातिपदिकसंज्ञा भवति। वयं जानीमः प्रथमानिर्दिष्टत्वात् निपातः पूर्वनिपातः गतसंज्ञकस्य ऊरी इति पदस्य पूर्वनिपातः भवति। ततः ऊरी प्रथमम् आगच्छति। ऊरी युग कृ युग त्वा इति भवति। अधुना नूतनसूत्रमस्ति समासे अनङ् पूर्वे त्वा यप् इति सूत्रेण अनङ् पूर्वके समासे त्वा इत्यस्य स्थाने ल्यप् आदेशः भवति। अत्र ऊरी कृ अनङ् नास्ति। अत्र स्वतः निमित्तानि पूरितानि, केवलं ऊरी कृ त्वा एव अस्ति। त्वा स्थाने ल्यप् आदेशः भवति। ऊरी कृ ल्यप्। अधुना नूतनसूत्रं ह्रस्वस्य पिति कृति तुक् इति वयं जानीमः। तत्र सूत्रं ह्रस्वस्य वर्णस्य तुक् आगमो भवति कृत्संज्ञके पित् प्रत्यये परे। अत्र कृ ल्यप् इति पित्
अस्ति अश्वमस्ति या अत्र हस्व अकारः अस्ति सैनिके पित् प्रत्ययपदे तुक् आगमः भवति ऊरि अत्र अनुबन्धनिष्कासं कृत्वा ऊरि कृ तुक् या ऊरीकृत्य इति रूपं भवति तदेव ऊरीकृतम् अपि पदं भवति अत्र प्रथमं अलौकिकविग्रहं नास्ति निपातसमासः इति कारणेन तदनन्तरम् ऊरि इति शब्दः कुगतिप्रातिः इत्यनेन समासः जायते अवगतं भगिनि अवगतं हा इति अस्ति समीचीनम् इत्युक्ते अत्र पश्यतु ऊरियोगः कृयोगः त्वा इत्यस्मिन् प्रसङ्गे अत्र ऊरियोगः कृयोगः त्वा इति समासः गतिसमासः अस्ति इति वयं जानीमः यतोहि गतिसंज्ञकस्य ऊरियोगः कृ इति गतिसंज्ञकस्य त्वा इत्यनेन यदा कृत्वा इत्यनेन समासः भवति गतिसमासः भवति तत्र समासे अनै पूर्वे त्वो ल्यप् इति सूत्रेण यदा समासः भवति तत्र यस्मिन् समासे पूर्वपदं नै भिन्नम् अव्ययं भवेत् पूर्वपदं नै भिन्नम् अव्ययम् अत्र ऊरि इति शब्दः अव्ययम् अस्ति नै नास्ति नै इति अव्ययं नास्ति परन्तु तद्भिन्नं तत् सदृशम् अव्ययम् अस्ति ऊरि इति तादृश ऊरि इत्यस्य अव्ययस्य परतः त्वाप्रत्ययः यदा भवति तादृशत्वाप्रत्ययस्य स्थाने ल्यबादेशः भवति समासे अनै पूर्वे त्वो ल्यप् इति सूत्रेण अतः ऊरियोगः कृयोगः ल्यप् इति भवति ल्यप् इत्यत्र य इति अवशिष्यते ऊरियोगः कृयोगः य इदानीं ह्रस्वस्य पिति कृति तुक् इत्यनेन अत्र पिति ल्यप् इति प्रत्ययः पिति अपि अस्ति पित् अपि अस्ति पकारः इत् अस्ति पिति अस्ति कृति अपि अस्ति कृत् प्रत्ययः अपि अस्ति अतः ह्रस्वस्य तुक् आगमः भवति कृ इति ह्रस्वः अस्ति ह्रस्वान्तः अस्ति तस्य तुक् आगमः भवति तर्हि तुक् कित् अस्ति इति कृत्वा कृ इत्यस्य अन्ते आयाति आद्यन्तौ टकितौ इत्यनेन कृयोगः तुक् योगः य तुक् इत्यत्र केवलं तकारः अवशिष्यते ककारः इत्संज्ञकः उकारः उच्चारणार्थः कृयोगः तकारः योगः ल्यप् य कृत्य इति भवति ऊरीकृत्य इति रूपम् एवमेव अन्यानि अपि पदानि भवितुम् अर्हति ऊरीकृतम् ऊरीकृता इति एवं रीत्या पदानि भवितुम् अर्हन्ति अस्तु तर्हि इदानीं समासे धन्यवादः भगिनि समासे अनै पूर्वे त्वो ल्यप् इति सूत्रं तत्र किं सरला भगिनी पठति वा नमस्कारः भगिनी समासे नै पूर्वक्तो ल्यप् यस्मिन् समासे पूर्वपदं नै भिन्न अव्ययं भवति तस्मिन् धातोः परस्य त्वा प्रत्ययस्य स्थाने ल्यप् प्रत्ययः भवति सिद्धान्तकौमुद्याम् अव्ययपूर्वपदे अनै समासे त्वो ल्यबादेश स्यात् न नै अनै पूर्व यस्मिन् सह अनय पूर्व तस्मिन् अनय इत्यनेन पर्युदासप्रतिषेधः नै भिन्न नै सदृशपदम् इति इत्युक्ते अव्ययं स्यात् किन्तु नै इति अव्ययं न स्यात् समासे सप्तम्यन्तम् अनै पूर्वे सप्तम्यन्तं त्व षष्ट्यन्तं ल्यप् प्रथमान्तम् अनेकपदमिदं सूत्रं स्वयं सम्पूर्णं समासे अनै पूर्वे त्वा ल्यप् इति अस्ति त्वः ल्यप् अस्ति षष्ठी अस्ति त्वा इत्यस्य समासे यस्मिन् समासे पूर्वपदं नै भिन्न नै सदृश अव्ययं भवति तस्मिन्
त्वा स्थाने ल्यप् आदेशः भवति इति ल्यप् आदेशः अस्ति प्रत्यय इति त्वापि प्रत्ययः अस्ति ल्यप् अपि प्रत्ययः अस्ति तो त्वा प्रत्यय ल्यप् इति प्रत्ययः नास्ति भगिनि ल्यप् इति आदेशः त्वा एव प्रत्ययः त्वा स्थाने ल्यप् आदेशः ल्यप् आदेशः किन्तु प्रत्यय स्थाने अनन्तरं वयं वदामः इति तद् वक्तव्यं स्थानिवत् आदेशो अनल्विदौ इत्यनेन प्रत्ययत्वं लभ्यते न तु साक्षात् न तु साक्षात् ओके अनै इति यत् अस्ति न नै इति नै समासः अस्ति तत्पुरुषसमासः इत्यस्य अर्थम् आगच्छति नै सदृश्य किन्तु नै भिन्न इति पर्युदासप्रतिषेधः अस्ति अस्मिन् नै इत्यस्य अर्थः इदानीम् उरि इति यत् अस्ति वयं जानीमः उर्यादि च्वि दाचश्च अनेन सूत्रेण उरि इत्यस्य वयं दृष्टवन्तः पूर्वं कथम् इत्यस्य क्रिययोगे गतिसंज्ञा अस्ति अपि क्रिययोगे आदि गतिसंज्ञा अस्ति चेत् तस्य उपसर्गसंज्ञा अपि भवति अनेन उपसर्गसंज्ञा अस्ति तदनन्तरं प्रागीश्वरनिपाता अधिकारे अस्ति तत्र निपातसंज्ञा अस्ति स्वरादिनिपात अनेन तस्य अव्ययसंज्ञा अपि अस्ति तो इदानीं यत् अव्ययम् अस्ति उरि इति अव्ययं भवति तस्य अर्थः नै भिन्नम् अस्ति तो किन्तु इति अव्ययः अस्ति तो अव्यय क्रिययोगे यत् अस्ति इस्य गतिसंज्ञा अस्ति अनेन क्रिययोगे यत् क्र आदौ यत् अव्ययम् अस्ति तस्य वयं जानीमः क्रियायोगे उपसर्ग इति भवति तो इति तस्य उपसर्गसंज्ञा भूत्वा वयं इत्यस्य समासे इति यत् क्रिययोगे उरि अस्ति इत्यस्य अव्ययसंज्ञा अपि अस्ति निपातसंज्ञा अपि अस्ति नै सदृश नै भिन्न अस्ति अनेन ल्यप् आदेश यदि कित्वा गतिसंज्ञा क्रिययोगे यदि प्रातिपदिकेन कित्वा अनेन तस्य समासः भवति तो इति समासस्य इति गतिसमासः भवति गतिसमासः अस्ति तो अनेन समासे यदि कित्वा स्थाने ल्यप् आदेशः भवति तो ल्यप् आदेशः यदि भवति तो इति कृत्य इति कृ य आगच्छति उरि कृ य तदनन्तरं वयं दृष्टवन्तः हस्यस्य प्रतिकृतित्वक् अनेन पित्वात् तुक् आगमः भवति आद्यन्तटकतोनेन तत्र अनुबन्धलोपानां तत्र कृत्य इति वयं दृष्टवन्तः उरि कृत्य इति भवति तो इति आहत्य अनुवृत्तिसूत्रमस्ति समासे अनै पूर्वे कित्वा ल्यप् अस्ति तो समासे इति सप्तमी विभक्तिविषय सप्तमी भवति तो समासविषये अनै पूर्वे इति नै तत्पुरुषसमासः भवति तस्मिन् नै इति पर्युदासप्रतिषेधः अस्ति नै सदृश नै भिन्न अत्र अस्माकं प्रकृत उदाहरणे उरि आगच्छति त्वः इति षष्ठी विभक्ति भवति त्वा इति प्रत्ययस्य इत्यस्य स्थाने षष्ठी विभक्ति स्थाने आदेशल्यप् प्रथमा विभक्त्याम् अस्ति इति अस्ति बहु सम्यक् भगिनि बहु समीचीनम् अत्र केवलम् एकं स्पष्टीकर्तुम् इच्छामि केवलम् ऊरि शब्दस्य गतिसंज्ञा भवति कृ धातुना योगे ऊरि योगः कृ इति समग्रस्य गतिसंज्ञा इति न केवलम् ऊरि शब्दस्य गतिसंज्ञा कृ धातोः योगे ओके इति स्पष्टीकर्तुम् इच्छामि तत्र मया किं कथम् उक्तं पूर्वमिति न जानामि परन्तु ऊरि इति शब्दस्य गतिसंज्ञा भवति कृ धातोः योगे तर्हि ऊरि इति शब्दस्य समासः कृत्य इत्यनेन कृदन्तप्रातिपदिकेन समासः गतिसमासः भवति वयम् उरि इति उपसर्ग वक्तुं शक्नुमः वा या न गतिसंज्ञा अस्ति उपसर्गाः क्रियायोगे इत्यत्र किम् उक्तं तत्र केवलं प्रादीनामेव उपसर्गसंज्ञा भवति खलु तो अत्र ऊरि इत्यस्य उपसर्गसंज्ञा नास्ति
उपसर्ग केवलं गतिसंज्ञा एव वक्तव्यं। तदेव मया चिन्तनं क्यप् ल्यप् कथम् आगच्छति इति। अत्र उरि इत्यस्य केवलं गतिसंज्ञा न तु उपसर्गसंज्ञा। अस्तु, प्रादीनाम् एव उपसर्गसंज्ञा प्रादय। हा अस्तु, वंशी भगिनी भवती पठतु अग्रे। अस्तु भगिनि, अस्तु। ल्यप् प्रत्ययः विधीयते त्वा प्रत्ययस्य स्थाने। त्वा प्रत्ययः कित् अतः स्थानिवदादेशो नल्विधौ इत्यनेन ल्यप् इति प्रत्यये कित्वात् अध्यारोपितः भवति। स्थानिवदादेशो नल्विधौ इति सूत्रेण आदेशः स्थानिवत् भवति। नाम स्थानिनि ये गुणाः सन्ति ते आदेशे अपि उपस्थिताः भवन्ति। जानीमः यत् यदा कोऽपि एकः एव कर्ता एकां क्रिया कृत्वा अन्यां क्रियां करोति तदा प्रथमा क्रिया येन धातुना व्यक्ता तस्य धातोः त्वा प्रत्ययः भवति। परन्तु यदि धातोः पूर्वम् उपसर्गः अस्ति इत्युक्ते यदि समासः अस्ति अपि च पूर्वपदं नै भिन्नम् अव्ययमस्ति तर्हि त्वा प्रत्ययस्य स्थाने ल्यप् प्रत्ययः विहितः भवति। यथा गत्वा किन्तु आगत्य, पठित्वा किन्तु प्रपठ्य, लङ्घित्वा किन्तु उल्लङ्घ्य। अपि च यदि तच्च अव्ययं नै इति निषेधवाचकम् अव्ययमस्ति आ अथवा अन् तर्हि द्वा प्रत्ययः एव तिष्ठति, ल्यप् प्रत्ययः तत्र न विधीयते। यथा कृत्वा अकृत्वा, पठित्वा अपठित्वा, अशित्वा अनशित्वा इत्यादीनि रूपाणि। पूर्वस्मिन् परिच्छेदे तत्र समासे नै पूर्वे त्वो ल्यप् इति सूत्रे उक्तं, तत्र त्वा स्थाने ल्यप् विधीयते नै भिन्न अव्ययमस्ति इति। यदि पूर्वपदे नै भिन्नम् अव्ययमस्ति इति उक्तम्, अतः तत्र ल्यप् विधानं त्वा प्रत्ययस्थाने ल्यप् विधानं भवति समासेषु इति अपि उक्तम्। अतः तत्र यदा ल्यप् विधानं जातं स्थानिवदादेशु नल्विधौ इत्यनेन कित्वं यदा त्वा प्रत्ययस्य अस्ति तदपि अध्यारोपः भवति ल्यप् प्रत्यये इति अपि जानीमः। तत्र स्थानिवदादेशु अल्विधौ इत्यनेन तत्र विधानं भवति, कित्वम् अध्यारोपं भवति। अतः तत्र स्थानिनि ये गुणाः सन्ति ते अपि आदेशे आगच्छन्ति इति तु अस्माभिः ज्ञायते एव। अतः तत्र कित्वम् अपि ल्यप् प्रत्यये यद्यपि पित् अस्ति तत्र कित्वम् अध्यारोपः जायते। अपि च तत्र कुत्र ल्यप् प्रत्यय विधानं भवति इत्युक्ते तत्र त्वा प्रत्यय विधानं कुत्र भवति इत्युक्ते तत्र यदि एकः एव कर्ता क्रियाद्वयं करोति, एकं कृत्वा अन्यं करोति इति, तत्र एकस्य क्रियाय अनन्तरम् अन्यं क्रिया करोति, अन्या क्रिया करोति, तत्र त्वा प्रत्ययस्य विधानं भवति इति तु सामान्यतया सर्वे जानीयुः। तत्र तु त्वा प्रत्यय विधानं भवति। परन्तु तत्र एकस्य यदि धातोः पूर्वोपसर्गः अस्ति इत्युक्ते तत्र यदि धातोः कृ धातुः अस्ति, यदि उदाहरणे तस्मात् पूर्वं यदि समासे नै भिन्नः अव्ययमस्ति तदा एव ल्यप् प्रत्यय विधानं भवति इति उक्तम्। इत्युक्ते तत्र ऊरीकृत्य इति उदाहरणं पश्यामः, तत्र ऊरी इति नै भिन्नः अव्ययमस्ति, तस्मात् कृ अपि च त्वा प्रत्यययोजनं भवति। तत्र त्वा स्थाने ल्यप् विधानं जातं, यतोहि ऊरी नै भिन्नः अस्ति। परन्तु यदि नै शब्दः अस्ति तस्मात् पूर्वं कृ इत्यस्य पूर्वं, तर्हि तत्र ल्यप् विधानं न भवति, त्वा एव तिष्ठति इति उक्तं। यथा उदाहरणे कृयोगः त्वा, तस्मात् पूर्वम् अ इति योजने नै भिन्नः नास्ति,
अकारेण तत्र निषिद्धवाचकशब्दः अस्ति इति कारणात् तत्र अकृत्वा एव तिष्ठति, तत्र ल्यप् विधानं न भवति इति अपि स्पष्टम् अस्ति। अपि च तत्र पठित्वा इति तु त्वान्तशब्दः अस्ति। यदि तत्र निषेधकवाक्यम् अस्ति, अपठित्वा एव भवति। अकारः नो चेत् अन् इत्युक्ते तत्र अच् वर्णेषु पूर्वे अन् इति निषेधक अव्ययं भवति। न अन् इति निषेधकवाक्यस्य किं वदामि, अत्र अपठित् अकृत्वा इति कीदृशसमासः? अकृत्वा इति अव्ययमस्ति किल, तत्र तु समासः अस्ति वा? अकृत्वा इति अव्ययमस्ति किल, अकृत्वा अपि अव्ययं भवति किल? अव्यय न, अकृत्वा इति अव्ययं वा इति भिन्नवार्ता। मम प्रश्नः अस्ति, अकृत्वा इत्यत्र समासः अस्ति वा न वा? समासः अस्ति किल, अकारः तत्रापि एकः शब्दः एव किल। अकारः इति अत्र अकृत्वा इत्यस्य अर्थः कः? नै समासः। विना विग्रहवाक्यं किम् अस्ति? न कृत्वा इति कीदृशसमासः? नैसमासः भवति वा? नैसमासः एव तत्र नैसमासः। तत्र नै इत्यत्र नकारस्य लोपः भवति वा न वा? आमां सत्यं न लोपो नै इत्यनेन तत्र नकारस्य लोपः। तर्हि अयोगः कृत्वा अकृत्वा इति अस्ति। तर्हि तदर्थम् अत्र उक्तमस्ति अस्मिन् सूत्रे किम् उक्तं? समासे अनै इति उक्तं। यदि नै अस्ति तदानीं तत्र त्वाप्रत्ययस्य स्थाने ल्यप् आदेशः न भवति। अत्र नै पूर्वपदं नै अस्ति, पूर्वपद नै भिन्नम् अस्ति, समासः अस्ति चेत् तत्र त्वाप्रत्ययस्य स्थाने ल्यप् आदेशः भवति। परन्तु पूर्वपदं नै अस्ति, नै इति अव्ययम् अस्ति, तर्हि त्वाप्रत्ययस्य स्थाने ल्यप् आदेशः न भवति। अतः अकृत्वा, अपठित्वा, अनश्चित्वा एतत् सर्वत्र नैसमासः अस्ति, अतः तत्र ल्यबादेशः न भवति। अनशित्वा इत्यत्र उत्तरपदम् आशित्वा अजादिः अस्ति खलु, अतः तत्र नुडागमः भवति तत्र नयः इत्यस्य नुडागमः भवति, नयः नकारस्य लोपः भवति। तर्हि अन् इति अवशिष्यते तत्र, अन् अशित्वा अनशित्वा। तस्मात् नुडचि सूत्रेण, तस्मात् नुडचि इत्यनेन सम्यक् इति अस्ति तत्र। तर्हि यदा त्वा प्रत्ययस्य स्थाने ल्यबादेशः, त्वा इति प्रत्ययः अस्ति, साक्षात् तृतीय अध्याये त्वा प्रत्ययस्य विधानं भवति। यदा त्वा प्रत्ययस्य विधानं भवति तदनन्तरं त्वा प्रत्ययस्य स्थाने यदा ल्यबादेशः भवति तर्हि ल्यप् इति आदेशः अस्ति, स्मर्तव्यं ल्यप् इति आदेशः अस्ति, प्रत्ययः नास्ति। कथं प्रत्ययत्वं ल्यप् इत्यत्र प्रत्ययत्वं कथं लभ्यते इति चेत् स्थानिवत् आदेशो अनल् विधौ इत्यनेन स्थानिनि ये गुणधर्माः सन्ति ते गुणधर्माः आदेशे अपि अध्यारोपिताः भवन्ति इति कृत्वा इदानीं ल्यप् इति अध्यारोपेण प्रत्ययत्वं ल्यप् प्राप्नोति। तर्हि इदानीं ल्यप् इति प्रत्ययः भवति। त्वा प्रत्ययः कित् अस्ति, तर्हि स्थानिनि कित्वम् अस्ति, तादृशकित्वं ल्यप् इति प्रत्यये अपि अध्यारोपितं भवति। अतः ल्यप् प्रत्ययः अपि कित् इति कृत्वा तत्र किम् अस्ति, नीत्वा इति यदा वयं वदामः, नीत्वा अथवा प्रणीय इति वयं वदामः, तत्र नी इति धातुः अस्ति, तत्र नी धातौ दीर्घ इकारः इगन्तम् अङ्गं, तर्हि तत्र ल्यप् इति एव प्रत्ययः अस्ति चेत् गुणादेशः स्यात् सार्वधातुकार्धधातुकयोः इत्यनेन, परन्तु गुणः न दृश्यते। तत्र प्रणीय इति वयं वदामः चेत् तत्र गुणादेशः न दृश्यते। किमर्थं न दृश्यते इति चेत् त्वा इति प्रत्यये यद् कित्वं वर्तते तस्य आदेशे अध्यारोपः ल्यप् इति इदानीं कित् जातं,
कित् अस्ति इति कृत्वा गुणनिषेधः, किनिति च इत्यनेन गुणनिषेधः इति कृत्वा प्रणीय इति रूपं लभ्यते तत्र। अस्तु, अवगतं वा? तर्हि अस्तु, सरला भगिनी भवती पठितवती खलु? तर्हि इदानीम् अग्रे अनिमा भगिनी पठतु। आम् आं भगिनि। ह्रस्वस्य पितिकृति तुक्। ह्रस्ववर्णस्य तुगागमः भवति कृत् संज्ञके पित् प्रत्यये परे। काशिकायां पितिकृति परतः ह्रस्वान्तस्य धातोः तुगागमो भवति। अनेन येषां धातूनाम् अन्तिमवर्णः ह्रस्व इकारः, ह्रस्व उकारः, ह्रस्व ऋकारः अथवा ह्रस्व अकारः, येषां ह्रस्ववर्णानां तुगागमो भवति पितिकृति परे। प्रत्ययः कृत् अपि भवेत्, पित् अपि भवेत्। अपित् कृत् प्रत्यये परे ह्रस्वस्वरस्य तुगागमः न भवति। कृ योगः क्त कृत अत्र ऋकारस्य तुगागमः न भवति। एवमेव कूतं कृतम् अकृत् पित् प्रत्यये परे अपि तुगागमः न भवति। तद्धिते सति पटुतरः, पटुतमः, तरप्तमप्। प्रत्ययः कृत् पित् अस्ति चेदपि धात्वन्ते ह्रस्वस्वरः नास्ति चेत् तुगागमः न भवति। आयोगः लू योगः ल्यप् आलूय ऊकारस्य तुगागमः न भवति। एवमेव संयोगः भूयोगः ल्यप् संभूय ह्रस्वस्य षष्ठ्यन्तं पिति सप्तम्यन्तं कृति सप्तम्यन्तं तुक् प्रथमान्तम् अनेकपदमिदं सूत्रम्। सूत्रं स्वयं सम्पूर्णं ह्रस्वस्य पितिकृति तुक्। अत्र ह्रस्ववर्णः यदा भवति तदनन्तरं कृत्संज्ञकः भवति, तत्र पितपि अस्ति चेत् तुगागमः भवति इति उक्तम्। अतः कृत्संज्ञकः भवेत्, पित्प्रत्ययः भवेत्, ह्रस्ववर्णः पूर्णं भवेत् चेदेव, सो कण्डीशन् त्रयम् अस्ति, तदा एव तुगागमः भवति इति उक्तम्। सो प्रथमं ह्रस्ववर्णः वयं स्वीकुर्मः। तत्र लू इति धातुः, आयोगः लू योगः ल्यप् इति अस्ति। तत्र लू इति ह्रस्वः नास्ति, अतः तुगागमः न भवति। आलूय इत्येव रूपं भवति यदा ल्यप् प्रत्ययः भवति। इदानीं कृति इति वयं पश्यामः। तत्र पटुतरः, पटुतमः, तत्र अकृत् प्रत्ययः सन्ति, अतः पटुतरः पटुतमः इत्येव भवति। तरप् तमप् तत्र पित् अस्ति, परन्तु किति इति कण्डीशन् तत्र न भवति, अतः पटुतरः पटुतमः इत्येव भवति, तत्र तुगागमः न भवति। इदानीं त प्रत्ययः यदा भवति, पिति इति कण्डीशन् अस्ति, तस्य कृते यदा त प्रत्ययः भवति, कृयोगः त, तत्र पित् नास्ति, अतः कृत इत्येव तिष्ठति। तदेव भवति। श्रूयते किल? आमामां, समीचीनं, सम्यक् अस्ति। इति कृत्वा ल्यपादेशे पित्वस्य किं महत्त्वम् इति चेत् ह्रस्वस्य पितिकृति तुक् इत्यस्य कार्यं। ल्यपादेशे पित् नास्ति, तर्हि ल्य इति प्रत्ययः अस्ति चेत् तदानीं ह्रस्वस्य पितिकृति तुक् कार्यं न कुर्यात् इति कृत्वा तत्र पित्वं स्थापितं ल्यपादेशे, येन ह्रस्वस्य पितिकृति तुक् इति कार्यं कुर्यात्। एतावता स्पष्टमस्ति वा? कोऽपि संशयः? संशयः नास्ति भगिनि। तत्र
कूतम् इति लिखितं कृतम् इति अस्ति किल एवमेव तत् उट्टङ्करदोषः अस्ति किल टङ्करदोषः कूतं क्रूयोगः त कृत अत्र ऋकारान्त तुगागमः न भवति एवमेव कूतम् इति लिखितं कृतं किल तत्र किमर्थं कूतं न स्यात् कू इति धातुः नास्ति वा न जानामि एवम् अस्ति वा अस्तु अस्तु पश्यामि भगिनि न जानामि अहं चिन्तितवती अस्तु अस्तु पश्यामि तप्रत्ययः अपित् प्रत्ययः अतः तुगागमः न भवति एवमेव कूत इति तत्र कृत इति तु उक्तं कृत इति तु आदौ उक्तं खलु कूतम् इति कूतमेव तत्र कूतम् इति तत्र त प्रत्ययः अस्ति कित् प्रत्ययः अस्ति इति कृत्वा तत्र इति कृत्वा तत्र किं शब्दे इति अस्ति तत्र अपित् प्रत्ययः इति कृत्वा तत्र किं तुगागमः न भवति अपि च ह्रस्वः अपि नास्ति ह्रस्वः अपि नास्ति प्रत्ययः कित् अपित् अस्ति इति कृत्वा तप्रत्ययः अपित् अस्ति इति कृत्वा तत्र न भवति ह्रस्वस्य पिति तुक् ओके तर्हि इदानीम् अग्रे गच्छामः एवमेव इति तत्र किम् ओके अनिमा भगिनी इदानीं पठितवती तर्हि किं श्रीराममहोदय पठितुमिच्छति वा अथवा न अत्र किं विजयलक्ष्मी भगिनी पठतु क्षम्यतां विजयलक्ष्मी भगिनी पठतु भवती आगतवती श्रूयते वा भगिनि आमां श्रूयते पठतु एवमेव ऊर्यादिगणे पठितानां शब्दानां कृ भू अस् इति धातूनां योगे गतिसंज्ञां कृत्वा समासः करणीयः समासे त्वा इत्यस्य स्थाने ल्यप् आदेशः भवति यथा उररीकृत्य इत्यत्र उररी योगः त्वा इति भवति त्वा इति भवति त्वा इत्यस्य स्थाने ल्यप् आदेशः भूत्वा उररीकृत्य इति रूपं सिद्ध्यति having accepted having assented एवमेव सकलाकृत्य having fragmented or having broken into pieces samshakalakrutya having reassembled fragments or having pieced together dhvamsakalakrutya having performed the art of destruction or having dismantled successfully bhramshakalakrutya having executed a fall having caused a lapse gulagudhakritya having performed something tender or sweet sajuhu kritya having acted together with someone or having done in companionship phalu kritya having borne fruit or having produced results vikli kritya having disturbed or having agitated akli kritya having afflicted or having caused distress evameva anyani samasthapadani bhavanti अत्र किं वक्तव्यं भगिनी किमपि नास्ति तर्हि साक्षात् अग्रे गच्छामः तर्हि ऊरीकृत्य अर्थं किम् ऊरीकृत्य ऊरि उररि द्वयोः अर्थः समानः अङ्गीकारं कृत्वा समानः अस्तु अस्तु कथं किमर्थं कथम् इति न
कथमिति प्रश्नः ऊरीकृत्य द्वे अपि द्वयोः अर्थः समानम् अस्तु तर्हि इदानीम् अस्तु भगिनि धन्यवादः इदानीं तत्र किं श्रीराम महोदय अग्रे पठितुम् इच्छति वा तत्र सूत्रम् नमस्कारः भगिनि श्रूयते वा आं श्रूयते पठति वा अस्तु भगिनि अभूत तद्भावः अस्ति श्वन्तः इति अस्ति तदेव खलु श्वन्तः प्रत्यग्रहणे तदन्तग्रहणम् इति परिभाषया श्वी इत्यस्य अर्थः अस्ति श्वन्तः इति श्वी इत्यस्य अर्थः अस्ति श्वन्तः इति प्रत्ययग्रहणे तदन्तग्रहणम् इति परिभाषया प्रत्यय श्वी इति प्रत्ययः तद्ग्रहणे तदन्तग्रहणं सः अन्तः प्रत्ययः प्रकृत्या सह एव स्वीकर्तव्यः इति कृत्वा तदन्तग्रहणं यस्य अन्ते श्री प्रत्ययः अस्ति तादृशशब्दस्वरूपस्य ग्रहणं भवति इति कृत्वा च्वन्तः इति अर्थः सिद्ध्यति अभूततद्भावे ऋग्वस्तियोगे सम्पत्कर्तरि च्विः अभूततद्भावे ऋग्वस्तिवियोगे सम्पत्कर्तरि च्विः अभूततद्भावे गम्यमाने सति अर्थात् विकारप्राप्तिः यस्याः प्रकृतेः जायते तादृशप्रकृतिः विकारवाचिशब्दः वर्तते तस्मात् शब्दात् विकल्पेन स्वार्थे स्वीप्रत्ययः भवति यदि कृ भू अस् इति एतैः धातुभिः योगे वर्तते सम्पत्कर्तरि वर्तमानात् प्रातिपदिकात् अभूततद्भावे गम्यमाने कृभ्वस्तिभिः कृ भू अस्ति धातुभिः योगे च्विः प्रत्ययः भवति कारणस्य विकाररूपेण अभूतस्य तदात्मना भावः अभूततद्भावः कारणं प्रकृतिः तस्यैव उत्तरम् अवस्थान्तरं विकारः अस्तु कारणं प्रकृतिः तस्यैव उत्तरम् अवस्थान्तरं विकारः तेन विकाररूपेण अभूतस्य अजातः इत्यर्थः तदात्मना भावः इत्यत्र तच्छब्देन विकारः परामृश्यते स एव विकारः आत्मा स्वभावः तेन विकारात्मना अभूततद्भावः अस्तु पुनः पठनीय भवति तेन यत्र प्रकृतिः न विवक्ष्यते तत्र प्रत्ययः न भवति यथा शुक्लं करोति इति प्रत्युदाहरणम् अस्मिन् उदाहरणे प्रकृतिः नास्ति इत्यतः स्वीप्रत्ययः अपि न भवति एतावता अहं किञ्चित् वदामि वा तदनन्तरम् सम्यक् सम्पूर्णं पठनीयं वा न सम्पूर्णं पठति चेत् सम्यक्तया बोधः भवति अर्धभागे पठति चेत् न इतोपि विवरणम् अस्ति तत्र प्रकृतौ अत्र विवक्षितायाम् एवंविधः अभूततद्भावः गम्यते अभूततद्भावे तच्छब्देन प्रकृतिविकारयोः अभेदविवक्षा प्रतिपाद्यते तेन यत्र प्रकृतिः विकाररूपम् आपद्यमाना तस्मात् अभिन्ना विवक्ष्यते तत्रैव प्रत्ययः भवति न तु यत्र कारणतः कार्यस्य भेदः विवक्ष्यते only when the effect is seen as non-different from the cause the pratyaya applies not even the effect is distinct from the cause not when the effect is
distant from the cause. Yatra tu bhedah यथा पठं करोति इति तत्र न तत्र प्रत्ययः भवति सम्पद्यतेः कर्ता सम्पद्यतेः कर्ता सम्पद्यकर्ता अनेन सूत्रेण प्रातिपदिकात् अभूततद्भावार्थे कृ भ्रू अस् इत्येतैः धातुभिः योगे ची प्रत्ययः विधीयते। अभूततद्भावार्थः नाम यः यथा नास्ति तथा सः भवति। विकारात्मतां प्राप्नुवत्यां प्रकृतौ आत्मतां प्राप्नुवत्यां प्रकृतौ वर्तमानात् विकारशब्दात् स्वार्थे च्विः वा स्यात् करोत्यादिवियोगे कृश्च भुश्च भूश्च कृश्च भूश्च अस्तिश्च तेषाम् इतरेतरयोगद्वन्द्वः कृप्वस्तयः तेषां कृप्वस्तीनां तेषां योगः कृप्वस्तियोगः तस्मिन् कृप्वस्तियोगे सम्पदनं सम्पद्यः तस्य कर्ता सम्पद्यकर्ता तस्मिन् सम्पद्यकर्तरि कृप्वस्तियोगे सप्तमन्तं सम्पत्कर्तरि सप्तमन्तं चिहि प्रथमान्तं त्रिपदमिदं सूत्रं प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः इत्येतेषाम् अधिकारः अनुवृत्तिसहितसूत्रम् अभूततद्भावे सम्पत्कर्तरि ज्ञाप्रातिपदिकात् प्रत्ययः परश्च च्विः तद्धिताः कृप्वस्ति योगे। दीर्घमस्ति अस्तु प्रयत्नं करोमि तावत्। अभूततद्भावे गम्यमाने सति इदानीं सी प्रत्ययः कदा भवति? अभूततद्भावे गम्यमाने अर्थात् विकारप्राप्तिः यस्याः प्रकृतेः जायते। इदानीं प्रकृतिः अस्ति तस्य यदा विकारः भवति परिणामः विकारः परिणमते यदा प्रकृति परिणमते तर्हि विकारः भवति। तादृशप्रकृतिः विकारवाचिशब्दः वर्तते। इदानीं प्रकृतिः कीदृशी भवेत्? विकारवाची भवेत्, विकारः तस्याः भवेत्। तस्मात् शब्दात् विकल्पेन स्वार्थे ची प्रत्ययः भवति। विकल्पेन ची प्रत्ययः भवति। स्वार्थे इत्युक्ते तत्र अभूततद्भावे इत्येव खलु भगिनि? स्वार्थे इत्यत्र स्वार्थे इत्युक्ते प्रत्ययस्य इतोपि विशेषार्थः नास्ति। कृभु अस् इति एतैः धातुभिः योगे वर्तते। तर्हि ची प्रत्ययः कदा भवति इति चेत् कृभु अस् इति एतैः धातुभिः योगे एव भवति। अन्येषां धातूनां प्रसक्तिः नास्ति। सम्पत्कर्तरि वर्तमानात् प्रातिपदिकात् अभूततद्भावे गम्यमाने कृप्वस्तिभिः धातुभिः योगे ची प्रत्ययः भवति। अत्र अभूततद्भाव इत्युक्ते प्रकृत्याः विकारः जायते तदा भवति ची प्रत्ययः कृभु अस् इति धातुभिः योगे एव तत्र भवति इति तावत् स्पष्टः अस्ति विषयः। इदानीं कारणस्य विकाररूपेण अभूतस्य तदात्मना भावः अभूततद्भावः कारणस्य विकाररूपेण अभूतस्य। इदानीं कारणम् अस्ति। कारणं कीदृशम् अस्ति
इत्युक्ते तत्र विकारः न जातः, कारणस्य विकारः न जातः, तादृश रूपेण स्थितस्य अभूत तद्भावः। इदानीं तादृशभावः इत्युक्ते यत्र विकारः न जातः तादृशस्थितिः या अस्ति सा अभूत तद्भावः इति अस्ति अर्थः। कारणं प्रकृतिः। इदानीं प्रकृतिः एव कारणरूपेण तिष्ठति। कारणं यदस्ति सा तर्हि प्रकृत्या वयं स्वीकुर्मः, प्रकृतिरूपेण स्वीकुर्मः। तस्यैव उत्तरम् अवस्थान्तरं विकारः। इदानीम् उदाहरणं सुवर्णम् अस्ति, तन्त्रम् अङ्गुल्यकम् अस्ति। सुवर्णं प्रकृतिः अस्ति, कारणम् अस्ति, तस्य विकारः जायते। तदेव विकारः उत्तरावस्था अस्ति। अङ्गुलीकम् इति उत्तरावस्था अस्ति। मम मनसि यत् अहं वदामि भगिनि तत् सर्वं तत् समीचीनम् अस्ति, परन्तु अस्मिन् प्रसङ्गे किं चिन्तनीयम् इति चेत् अशुक्लः घटः इति चिन्तयति चेत् अशुक्लः घटः इति प्रकृतिः, अशुक्लः घटः इति वदति, तर्हि घटः अत्र प्रकृतिः, तस्यां प्रकृतौ अशुक्लत्वं वर्तते। तर्हि तस्य उत्तरावस्था का इति चेत् इदानीं शुक्लरूपं प्राप्यते। तर्हि सा प्रकृतिः एव इदानीं विकारः प्राप्यते शुक्लरूपेण। तर्हि तादृशविकारवाची शुक्लवाची शब्दात् तत्र विकल्पेन च्वी प्रत्ययः भवति कृभु अस्ति इत्येतैः योगे। अत्र अस्तु, एतादृशविकारः इत्युक्ते स्वस्य विकार घट, इदानीं स्वर्णस्य विकारः नापेक्षते तु तत् अत्र कश्चन गुणपरिवर्तनं भवति प्रायः तादृशसन्दर्भे एव। आमां, गुणस्य परिवर्तनम्। अस्तु, तदानीमेव वयम् अत्र वदामः यत् पूर्वं तथा नासीत्, इदानीं तथा अभूत् इति। अपि च एवं रीत्या एव वक्तव्यम्। अशुक्लः घटः शुक्लः भवति इति एवं वदामः। तत्र स्वर्णस्य उदाहरणे तथा वक्तुं न शक्नुमः खलु। पूर्वमपि स्वर्णः एव, इदानीमपि स्वर्णः एव। तर्हि तत्र विकारः इत्युक्ते आत्मनः विकारः नास्ति, तु गुणस्य विकारः इति स्वीकर्तव्यम्। अस्तु, तेन विकाररूपेण अभूतस्य अजातः इत्यर्थः। इदानीं विकारः न जातः, कस्यचित् इदानीं घटः, कश्चित् घटः अस्ति, तस्य विकारः न जातः। इदानीं पूर्वावस्थायाम् अशुक्लः अस्ति, तदनन्तरं शुक्लवर्णयुक्तः भवति। तर्हि तदात्मना भावः इत्यत्र तत्शब्देन विकारः परामृश्यते। इत्युक्ते अत्र तदात्मना इति पूर्वस्मिन् वाक्ये एव अस्ति। पूर्वं यद् वाक्यमस्ति, कारणस्य विकाररूपेण अभूतस्य तदात्मना भावः अभूततद्भावः इति उक्तं खलु। तर्हि अभूततद्भावः इत्यस्य विवरणं, तर्हि कारणं, तत्र कारणस्य इति उक्तं, कारणं नाम प्रकृतिः, तस्य उत्तरावस्था एव विकारः। तेन विकारेण अभूतस्य तादृश अजातः यः पूर्वं तथा नासीत्, इदानीं तदात्मना भावः, इदानीं तथा अभूत्। अतः तत्र तदात्मना इत्यनेन तत्शब्देन विकारः परामृश्यते। इदानीम् अस्तु, कारणं प्रकृतिः अस्ति, तस्यैव अवस्थान्तरं विकारः। अस्तु, विकाररूपेण अभूतस्य अजातः इत्यर्थः। इदानीम् अजातः कुत्र इदानीम् अत्र मूलवाक्यमस्ति, कारणस्य विकाररूपेण अभूतस्य तदात्मना भावः अभूततद्भावः।
तर्हि तत्र प्रत्येकं पदस्य विवरणं दीयमानम् अस्ति अत्र कारणं नाम किं विकारः नाम किं विकाररूपेण अभूतस्य इत्युक्ते तत्र प्रकृति अवस्थायां यदस्ति यद्वस्तु अस्ति अजातः इत्युक्ते विकारं न एतावता न प्राप्तं विकारः न प्राप्तः तादृशस्य तदात्मना भावः इदानीं विकारः प्राप्तः तदात्मना भावः इत्युक्ते विकारः प्राप्तः ओ तद्भावः इत्युक्ते नूतन अवस्था तद्भावः इत्युक्ते अस्तु अभूतस्य तद्भावः नूतनभावः पूर्वम् अभूतः अजातः इदानीं कारणरूपेण प्रकृतिरूपेण यत् अस्ति इदानीं नूतन अवस्था प्राप्ता तादृशस्य भावः अभूत तद्भावः तदात्मना भावः इत्यत्र तच्छब्देन विकारः परामृश्यते स एव विकारः आत्मा इत्युक्ते स्वभावः तेन विकारात्मना अभूत तद्भावः तत्र तदात्मना भावः तत् अभूत तद्भावः इति वाक्यं पूर्वं लिखितमस्ति तस्य एव विवरणमस्ति आत्मा इत्युक्ते स्वभावः तदात्मना इति अस्ति तत्र आत्मशब्दस्य स्वभावः अस्ति केन विकारात्मना इदानीं विकारः प्राप्तः खलु तदात्मना विकारः प्राप्तः तादृशस्य भावः अभूत तद्भावः तेन यत्र प्रकृतिः न विवक्ष्यते तत्र प्रत्ययः न भवति यथा शुक्लं करोति इति प्रत्युदाहरणम् अस्ति इदानीं शुक्लं करोति इत्यत्र प्रायः अत्र विकृतिभावः न विवक्षितः खलु केवलं प्रकृतिः न विवक्ष्यते इति चेत् प्रकृतिः न विवक्ष्यते यत्र प्रकृतिः न विवक्ष्यते इत्युक्ते अत्र अस्मिन् वाक्यं कीदृशम् अस्ति शुक्लं रामः शुक्लं करोति इति अस्ति तत्र शुक्लम् इति केवलं वर्णं करोति इति अत्र दत्तमस्ति परन्तु तत्र प्रकृतिः का घटः इति न उक्तं खलु रामः शुक्लं घटं करोति इति न उक्तं खलु रामः केवलं शुक्लं करोति तत्र प्रकृतिः न विवक्षितः प्रकृतिः इत्युक्ते कारणं यस्य विकारः जायते इदानीं प्रकृतिः कारणं न उक्तं केवलं तत्र गुणः एव उक्तः वर्तते शुक्लम् इति गुणः एव उक्तः इति कृत्वा अस्मिन् सन्दर्भे प्रकृति अभावात् सी प्रत्ययः न भवति इत्युक्ते कथं वक्तव्यम् इति चेत् अत्र च्वी प्रत्ययः करणीयः चेत् एवं रीत्या वक्तव्यं रामः अशुक्लं घटं शुक्लं करोति इति एव वदति चेत् तत्र प्रकृतिः अस्ति प्रकृतेः पूर्व अवस्था अस्ति इदानीं नूतनावस्था अस्ति सर्वम् अस्ति तादृशसन्दर्भे च्वी प्रत्ययः भवति इदानीम् अर्धभागः एव अस्ति खलु अस्मिन् भागे शुक्लं करोति तावदेव अस्ति तत्र प्रकृतिः का इति न अवगम्यते पूर्वावस्था का इति न अवगम्यते केवलं नूतनावस्था शुक्लम् इति अवगम्यते तावदेव अवगम्यते एतादृशम् अस्ति चेत् न भवति तर्हि इदानीं रामः अशुक्लं शुक्लं करोति इति वदामश्चेत् पर्याप्तं भवति वा घटं न पर्याप्तं न भवति अशुक्लं शुक्लं करोति इति पर्याप्तं न भवति अशुक्लं प्रकृतिः का अशुक्लं घटम् इति वक्तव्यं प्रकृतिः वक्तव्या सम्यक्तया वक्तव्या स्पष्टतया वक्तव्या तदानीमेव यतोहि तत्र सम्पद्यकर्ता कः अत्र कः तत्र विकारं प्राप्नोति घटः एव विकारं प्राप्नोति खलु तत्र कर्तरि वर्तते चेत् एव स्वीप्रत्ययः भवितुमर्हति अस्तु अवगतम् अस्मिन् उदाहरणे प्रकृतिः नास्ति इत्यतः च्वी इति प्रत्ययः अपि न भवति प्रकृतौ अत्र विवक्षितायाम् एवं विधः अभूततद्भावः गम्यते अस्तु इदानीं यदि प्रकृतिः
उक्ता वर्तते। इदानीं प्रकृतिः घटः इति उक्तवत्, घटं शुक्लं अशुक्लं घटं शुक्लं करोति, घटं अशुक्लं शुक्लं करोति खलु। तर्हि तत्र अभूततद्भावः गम्यते इति अस्ति। अभूततद्भावे तच्छब्देन प्रकृतिविकारयोः अभेदविवक्षा प्रतिपाद्यते अभूततद्भावे तच्छब्देन। इदानीम् अभूततद्भावः इति शब्दः अस्ति, तत्र तच्छब्दः अभूत तद् इति अस्ति तच्छब्दः, तेन प्रकृतिविकारयोः अभेदविवक्षा प्रतिपाद्यते। इदानीं प्रकृतिः अस्ति, विकारः अस्ति, अनयोः अभेदविवक्षा। इदानीम् अस्तु, इदानीं यः प्रकृतिः अस्ति तस्यैव विकारः, तस्याः एव विकारः विवक्षितः वर्तते इति अहं चिन्तयामि। पठित्वा एव तेन यत्र प्रकृतिः विकाररूपम् आपद्यमाना तस्माद् अभेदविवक्षा इत्युक्ते अत्र घटः एव अस्ति, घटे एव विकारः अस्ति, तर्हि अत्र घटः इदानीं पटः न जातः खलु, अतः तत्र एकस्मिन्नेव पूर्वावस्था इदानीम् उत्तरावस्था, अतः अभेदः, प्रकृतिविकृत्योः अभेदः, यतोहि घटः एव अस्ति, एका एव व्यक्तिः इति कृत्वा अभेदविवक्षा। सुन्दरः पुरुषः उन्नतः अस्ति इति वयं वदामः चेत् सुन्दरः कः, सः एव उन्नतः, उन्नतः कः, सः एव सुन्दरः, सः कः, सः तु रामः खलु। तत्र अभेदविवक्षा। प्रकृति अस्ति, तस्यैव विकारः अस्तु, घटः अस्ति, तस्य विकारः इदानीं मम तु नैयायिकानाम् अवगमनम् अस्ति। अशुक्लः शुक्लः इति वदति चेत् अशुक्लः कः, सः अपि घटः, शुक्लः कः, सः अपि घटः, तर्हि तत्र अभेदः अस्ति खलु। यत्र विशेषभावः अस्ति तत्र अभेदः भवति खलु। आमां सत्यं, यतोहि अत्र प्रकृतिघटः अस्ति, तस्य विकारः न भवति, तु तस्य विकारः भवति इति इदानीम् अत्र वदति। अत्र वैयाकरणानां मतानुसारं तत्र तस्य प्रकृतेः विकारः अस्ति, तु एका एव प्रकृतिः, तस्यैव विकारः, तु अत्र कः भेदः इति चेत् मम अवगमनमस्ति गुणस्य एव विकारः अस्ति, तु साक्षात् प्रकृतेः विकारः नास्ति। सा एका एव प्रकृतिः भवेत्, तस्य गुणस्य परिवर्तनं यत्र भवति इति मम अवगमनम् एवमस्ति। यतोहि मम क्लेशः अस्ति भगिनि अत्र। अभेदसम्बन्धस्य विषये क्लेशः अस्ति वा? आम्, इत्युक्ते पूर्वं घटः अस्ति, घटः घटः एव अस्ति, तु कुत्र परिवर्तनं विकारः जातः इत्युक्ते गुणे एव विकारः जातः तु इति भेदः अस्ति इति चिन्तयामि। गुणे तु भेदः अस्ति, परन्तु तत्र मूलवस्तु किम् अस्ति? घटः अस्ति, घटे तत्र विकृतः घटः अपि च प्रकृतः यः घटः, तत्र भेदः नास्ति खलु। यद्यपि वर्णः भिन्नः अस्ति, समानमेव। घटः घटे कोऽपि विकारः न जातः, घटे घटः एव अस्ति, घटत्वम् इदानीमपि अस्ति। सत्यं, तु गुणे एव, तत्र विद्यमानगुणे एव विकारः जातः, तु तत्र किञ्चित् प्रकृते अपि आरोप्यते इति चिन्तयामि। प्रकृतिविकारं प्राप्नोति इतिवत् अस्ति किञ्चित् इति तत्र एवं रीत्या व्याख्यानेषु अस्ति। प्रकृतिविकारयोः अभेदविवक्षा अस्ति द्वयोः, यतोहि तत्र मूलवस्तु समानम्, अधिकरणं समानम् अस्ति इति कृत्वा
तत्र भेदः नास्ति एतादृशसन्दर्भः इत्युक्ते प्रकृति एका अस्ति तत्र गुणः अस्ति तस्य सम्पूर्णतया यथा भवान् वदति स्वर्णम् अस्ति इदानीम् आभरणरूपेण परिवर्तितम् इति वदति खलु तत्र प्रकृतिविकारः समानता अस्ति यतोहि तत्र स्वर्णमेव अस्ति आभरणम् अभिन्ना अस्ति न परन्तु तत्र गुणस्य परिवर्तनं न जातं खलु अत्र अभूततद्भावः नास्ति खलु तत्र अभूततद्भावः नास्ति तत्र किन्तु रूपस्य परिणामं भिन्नं भवति न परिवर्तनं जातं किल परिवर्तनं जातं परन्तु अभूततद्भावः अस्ति वा तत्र अत्र सुवर्णम् आभरणम् आभरणीकृतमिति आभरणीकृतम् इत्युक्ते पूर्वम् अनाभरणं सुवर्णम् आभरणम् अभूत् इति एवं रीत्या वक्तव्यम् अनाभरणं सुवर्णं भवति वा यतोहि अत्र न भवति इति भातितम् गुणानामेव अस्ति इति मम अवगमनम् अस्ति गुणानाम् इत्युक्ते स्पष्टीभवति इत्यत्र स्पष्टता गुणः अत्र किञ्चित् परिशीलनं कुर्मः कुत्र कुत्र भवति इति कतिचन उदाहरणानि स्वीकृत्य वयं द्रष्टुं शक्नुमः इत्युक्ते अनाभरणम् आभरणं भवति इति वयं वदामः चेत् पूर्वम् आभरणं नासीत् इदानीम् आभरणं जातम् इति वक्तुं शक्नुमः खलु परन्तु प्रकृतेः विकारः जातः किल भगिनी तत्र प्रकृतेः विकारः न भवेत् इति विकारः रूपस्य विकारः अपि जातः गुणस्य अपि विकारः जातः किल इत्युक्ते यदा वयम् आभरणम् इति वयं वदामः यद्यपि आभरणे स्वर्णम् अस्ति परन्तु आभरणं दृष्ट्वा वयं सुवर्णम् इति न वदामः आभरणं दृष्ट्वा आभरणम् इति एव वयं वदामः आभरणम् इति भिन्नपदार्थः स्वर्णम् इति भिन्नवस्तु आभरणम् इति भिन्नवस्तु स्वर्णम् इति भिन्नवस्तु खलु सत्यं तदेव मम अपि चिन्तनम् अतः यदि वस्तु भिन्नमस्ति तर्हि तत्र अभूततद्भावः कथं यतोहि घटं शुक्लम् अशुक्लं करोति न शुक्लं शुक्लीकरोति इति घटः एवमेव भवति परन्तु तत्र गुणस्य परिवर्तनं जातं किल अन्येषु उदाहरणेषु अस्पष्टं स्पष्टं करोति इति स्पष्टीकरोति तत्र तु गुणस्य अत्र तु मूलपदार्थः एव परिवर्तनं जातं किल तत्र अस्पष्टं स्पष्टं भवति इति नास्ति भगिनि तत्र प्रकृतिः का इति भवत्या न उक्तम् अस्पष्टं स्पष्टं भवति इति नास्ति सम्यक् नास्ति अस्पष्टं वाक्यं स्पष्टीभवति अस्पष्टं स्पष्टीभवति इति न अस्पष्टं वाक्यम् अथवा वचनं स्पष्टं भवति शब्दः ओके अस्तु अस्पष्टम् इति वाक्यं अस्तु तर्हि तत्र भवति परन्तु तत्र वाक्यमेव भवति किल वाक्यस्य किमपि परिवर्तनं जातं किल परन्तु सुवर्णे तत्र तु इति कृत्वा स्वर्णम् अपि च आभरणं तत्र न भवेत् अचि प्रत्ययः न भवेत् उपादानकारणं भवति परन्तु अभूततद्भावः न भवति इति चिन्तयामि आं समीचीनं तथा न भवति तत्र स्वर्णं तदेव मया आदौ उक्तं तत्र स्वर्णम् अपि च आभरणम् अत्र भिन्नभिन्नवस्तु अस्ति अत्र वस्तु एकं वस्तु भवेत् एकं वस्तु अस्ति चेदेव सम्पद्यकर्तरि इति वक्तुं शक्नुमः वस्तु भिन्नद्वयं रूपद्वयम् अस्ति चेत् तत्र न भवति एकस्यैव वस्तुनः पूर्वम् एकं विशेषणम् आसीत् इदानीं नूतनविशेषणं जायमानम् अस्ति अशुक्लत्वम् इति पूर्वं विशेषणम् आसीत् इदानीं शुक्लत्वम् इति विशेषणं जायमानम् अस्ति तस्मिन्नेव वस्तुनि तदानीमेव ची प्रत्ययः भवति अत्र स्वर्णम् अपि च आभरणं तथा नास्ति स्वर्णस्य कश्चन तत्र किञ्चित् विशेषणम् अस्ति तस्यैव विशेषणस्य परिवर्तनं जायमानम् इति नास्ति तत्र
अत्र कारणस्य विकाररूपेण अभूतस्य इति। अहं किं चिन्तयामि महोदय, श्रीराम महोदय, समयः बहु अतीतः, अतः अत्र सम्यक् अस्ति एतावता, तत्र एव स्थगनं कुर्मः। एतावता यत् पठितं तत् पुनः पठन्तु, अग्रिमसप्ताहे इतः अग्रे भवती उक्तवती सम्यक् एव, वस्तु भिन्नं एवमेव अस्ति, नैयायिकानां मतमपि एवमेव अस्ति। तो अत्र इति कृत्वा सुवर्णमपि च आभरणं भिन्नं तु तत्र गुणसपरिवर्तनं न दृश्यते। अत्र तु केवलं गुणस्य परिवर्तनं यत्र भवति तत्र तु विकारशब्दस्य विषये किञ्चित् भ्रमः अस्ति। तद् किम् इति, किं प्रकृतिविकृत्योः अभेदः इत्यत्र भ्रमः वा? किञ्चित् विकारः कस्य भवति, विकारयुक्तः इति अस्ति, विकारः कीदृशविकारः, विकारः इत्युक्ते मम भ्रमसि विकारः इत्युक्ते प्रकृतेः विकारः न भवति, गुणस्य विकारः यत्र भवति इति स्वीकरोमि। ओ अस्तु, तस्य विषये चिन्तनं कुर्मः अग्रिमसप्ताहे, भवान् अपि चिन्तयतु, अग्रे पश्यामः। अस्तु, धन्यवादः। अस्तु, तर्हि धन्यवादः, अत्र स्थगनं कुर्मः। धन्यवादः भगिनि, धन्यवादः भगिनि, नमस्कारः। धन्यवादः, नमस्कारः।